നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। रविवारे समापन्नायाम् आगोल वनिता क्रिकेट् क्रीडायां भारतीय वनिताः किरीटं सम्पादितवत्यः। नवी मुम्बै DY पाटिल क्रीडाङ्गणे समागतायाम् अन्तिमचरणक्रीडायां टॉस् विनष्टहेतोः बैटिङ्ग्स् स्वीकृत्य मत्सररङ्गे क्रीडासक्ताः भारतवनिताः निश्चित 50 ओवर मध्ये 98 धावनाङ्गाः सम्पाद्य विजयपथम् आरुरुहुः। 87 धावनाङ्गान् सम्पाद्य प्रारम्भिक शेफाली वर्मा एव भारतस्य उन्नतविजेत्री पदवीम् आरुरोह। अर्धशत धावनाङ्गान् सम्पादिता दीप्ति शर्मा 45 धावनाङ्गान् सम्पाद्य स्मृति मन्धाना 34 धावनाङ्गान् सम्पादिता ऋचा घोष विजयपथम् आगन्तुं सहायिनः इव अवर्तन्त। वर्षाहेतोः सार्ध एकघण्टासमयं यावत् क्रीडा विलम्बं सञ्जाता आसीत्। रविवारे रेलयानात् युवतीं बहिः निष्कासितसम्भवे आगस्कारिणं रक्षपुरुषाः अगृह्णन्। रविवारे रात्रौ न्यूदेल्ही अनन्तपुरी रेल्याने वर्कला देशादेव रेल्यानमागत्य सुरेश कुमार नाम आगस्कारी युवतीं यानात् निष्कासितवान्। बोधरहितां ताम् अतिगुरुतरायाम् अवस्थायां वर्कला निजीय आतुरालये प्रविष्टा अस्ति। आगस्कारी च मद्यलहरीं स्थितः सन्नेव युवतीम् आक्रमितवान् इति कथ्यते। धन्यवादः।